श्रीपादराजं शरणं प्रपद्ये घोरकष्टोद्धारणस्तोत्रम्। ॐ श्रीपादश्रीवल्लभत्वं सदेव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान् नमस्ते। त्वन्नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत् सद्गुरुस्त्वम्। त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यम्। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान् नमस्ते। नान्यस्त्रातादापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान् नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान् नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठेन्यतो भक्त्या स श्रीदत्तो प्रियो भवेत् इति घोरकष्टोद्धारणस्तोत्रम्।